मित्राणि नमस्कारः। एकादशकक्ष्यायाः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य द्वितीयपाठस्य अनुशिक्षणे भवतां स्वागतम्। भो मित्राणि, अद्य वयं द्वितीयपाठस्य तृतीयं भागं पठामः। पूर्वभागे आचार्यः खाद्यपदार्थानां विषये गरिष्ठखाद्यपदार्थाः अल्पम् एव ग्रहणीयाः, अल्पभक्षणेन सुपाच्यानि एव भवन्ति, अपि च लघुखाद्यपदार्थाः अपि मात्रानुसारम् एव ग्रहणीयाः इति बोधितवान्। अस्मिन् भागे पुनः शिष्याः ऋतुभुक् इत्यस्मिन् विषये प्रश्नं कुर्वन्ति। शिष्याः: अथ तावत् ऋतुभुक् इति कः भवति? अधुना शब्दार्थान् अवगच्छामः। अथ तावत् इति अव्ययपदम् अस्ति। वस्तुतः इत्यर्थः ऋतुभुक् अर्थात् ऋत्वनुकूलं भोजनं भक्षयति इति भावः। भवति इति वर्तते इत्यर्थः, अर्थात् ऋतुभुक् इत्यस्मिन् विषये वयं ज्ञातुमिच्छामः। आचार्यः: साधु पृष्टं कति ऋतवः जानीथ? अधुना शब्दार्थान् अवगच्छामः। साधु इति समीचीनम् इत्यर्थः अस्ति। पृष्टम् अर्थात् पृष्टवान् इति। कति अर्थात् प्रश्नवाचकशब्दः अस्ति। ऋतवः अर्थात् मासद्वयात्मकः प्रकृतिपरिवर्तनयुक्तः कालः अथवा शिशिरवसन्तः इत्यादयः सन्ति। जानीथ अर्थात् जानन्ति इति भावः। अग्रिमं वाक्यं वर्तते: शिष्याः जानीमः वयं ऋतवः षट्: ग्रीष्मः, वर्षा, शरत्, शिशिरः, हेमन्तः, वसन्तः चेति। अधुना शब्दार्थान् अवगच्छामः। जानीमः अर्थात् जानन्ति इति भावः। वयम् अर्थात् छात्राः इति भावः। ऋतवः अर्थात् मासद्वयात्मकः प्रकृतिपरिवर्तनयुक्तः कालः अथवा शिशिरवसन्त इत्यादयः इति भावः। षट् अर्थात् संख्यावाचकशब्दः इति। ग्रीष्मः इत्यत्र ग्रीष्म इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् तपः इति। वर्षा अत्र वर्षा आकारान्त स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् वृष्टिः इति। शरद् इत्यत्र शरद् इति दकारान्त स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् वर्षावसानः इति। शिशिरः अर्थात् शीतः अथवा कम्पनम् इति। हेमन्तः अर्थात् हिमागमः इति। वसन्तः अर्थात् ऋतुराजः इति। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। जानीमः अर्थात् जानन्ति। वयम् इति सर्वनामपदं केषां कृते प्रयुक्तम्? वयम् इति सर्वनामपदं छात्राणां कृते प्रयुक्तम्। के जानन्ति? छात्राः जानन्ति। छात्राः कान् जानन्ति? छात्राः ऋतून् जानन्ति। ऋतवः कति भवन्ति? ऋतवः षट् भवन्ति। षट् ऋतवः के सन्ति? षट् ऋतवः ग्रीष्म, वर्षा, शरद्, शिशिर, हेमन्त, वसन्ताः सन्ति। हिमस्य आच्छादनं कस्मिन् ऋतौ भवति? हिमस्य आच्छादनं हेमन्तर्तौ भवति। तपः कस्मिन् ऋतौ भवति? तपः ग्रीष्म ऋतौ भवति। चेति इत्यत्र सन्धिः विच्छेदश्च कः? चेति इत्यत्र गुणसन्धिः विच्छेदश्च च इति। अग्रिमं वाक्यं वर्तते: आचार्यः सत्यम् उक्तं यदि आहारः ऋतोः अनुसारं न खाद्यते तस्मादपि स्वास्थ्यस्य हानिः भवति। अधुना शब्दार्थान् अवगच्छामः। सत्यम् अर्थात् यथार्थम् इति। उक्तम्
अत्र वच् धातुः क्त प्रत्ययः उक्त इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् कथितम् इति भावः। आहारः अर्थात् भोजनम् इति। ऋतोः अर्थात् मासद्वयात्मकः प्रकृतिपरिवर्तनयुक्तः कालो वा इति। अनुसारम् अर्थात् अनुकूलम् इति। खाद्यते अत्र खाद् उभयपदी धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तरूपं वर्तते, अर्थात् भक्ष्यते इति। तस्मात् इति पदं तद् दकारान्त सर्वनाम पुंलिङ्गशब्दः पञ्चमी विभक्तेः एकवचनान्तम् अस्ति, अर्थात् आहारात् इति भावः। हानिः इत्यत्र हानि इकारान्तस्त्रीलिङ्गे प्रथमा विभक्तेः एकवचनान्तरूपं वर्तते, अर्थात् क्षयः अथवा नष्टम् इति। अस्याः पङ्क्तेः आशयः अस्ति भोजनं समयानुसारं करणीयम्। यदि भोजनं समयानुसारं न भविष्यति तदा स्वास्थ्यम् अपि सम्यक् न भविष्यति, अर्थात् स्वास्थ्यस्य हानिः भविष्यति इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। सत्यम् उक्तम् इति केन कथितम्? सत्यम् उक्तम् इति आचार्येण कथितम्। भवति का भवति? हानिः भवति। कस्य हानिः भवति? स्वास्थ्यस्य हानिः भवति। तस्माद् इति सर्वनामपदं कस्य कृते प्रयुक्तम्? तस्माद् इति सर्वनामपदम् आहारस्य कृते प्रयुक्तम्। कस्मात् स्वास्थ्यस्य हानिः भवति? आहारात् स्वास्थ्यस्य हानिः भवति। आहारात् स्वास्थ्यस्य हानिः कथं भवति? यदि आहारः ऋतोः अनुसारं न खाद्यते तदा तस्मात् आहारात् स्वास्थ्यस्य हानिः भवति। अग्रिमं पद्यम् अस्ति तस्याशिताद्यादाहारात् बलवर्णं च वर्धते तस्यर्तु सात्म्यं विदितं चेष्टाहारव्यपाश्रयम्। अस्य श्लोकस्य पदच्छेदं कुर्मः। तस्य अशित आद्यात् आहारात् बलवर्णं च वर्धते तस्य ऋतु सात्म्यं विदितं च इष्ट आहार व्यपाश्रयम्। पदान्वयः अस्ति तस्य इष्ट आहार व्यपाश्रयं ऋतुसात्म्यं च विदितं तस्य अशितात् आद्यात् आहारात् बलवर्णं च वर्धते। अधुना शब्दार्थान् अवगच्छामः। तस्य अर्थात् आहारस्य इति भावः। इष्ट आहार व्यपाश्रयम्। इष्टम् अर्थात् उचितम् इति। आहारः अर्थात् भोजनम् इति। व्यपाश्रयम् इत्यत्र वि अप आ उपसर्गेभ्यः श्री धातोः अच् प्रत्ययः व्यपाश्रय अकारान्त विशेषणवाचक नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचनान्तरूपं विद्यते, अर्थात् विश्वासः कर्तव्यः इति। ऋतुसात्म्यम् अर्थात् ऋतु अनुसारं विदितम्। अत्र विद् धातुः क्त प्रत्ययः विदित इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् ज्ञातम् अथवा जानाति स्म इति। बलवर्णम् अर्थात् शक्तिसौन्दर्यम् इति। तस्य अर्थात् पुरुषस्य इति भावः। अशितम् इत्यत्र अश् धातुः क्त प्रत्ययः अशित अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचनान्तरूपं वर्तते। तृप्तम् इत्यर्थः। आहारात् इत्यत्र आहार इति अकारान्त पुंलिङ्गशब्दः पञ्चमी विभक्तेः एकवचनान्तम् अस्ति, अर्थात् भोजनात्। आद्यात् इति पदम् आद्य इति अकारान्त विशेषणवाचक पुंलिङ्गशब्दः पञ्चमी विभक्तेः एकवचनान्तम् अस्ति, अर्थात् प्रथमात् इति भावः। वर्धते अत्र वृद् धातुः लट् लकारस्य
प्रथमपुरुषस्य एकवचनान्तम् इति। वृद्धिः भवति अथवा एधते इत्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। व्यपाश्रयम् अर्थात् विश्वासं करोति। तस्य इति सर्वनामपदं कस्य कृते प्रयुक्तम्? तस्य इति सर्वनामपदम् आहारस्य कृते प्रयुक्तम्। कः विश्वासं करोति? पुरुषः विश्वासं करोति। पुरुषः कस्मिन् विषये विश्वासं करोति? पुरुषः उचितभोजनविषये विश्वासं करोति। विदितम् अर्थात् जानाति स्म। कः जानाति? पुरुषः जानाति। पुरुषः किं जानाति? पुरुषः ऋतुसात्म्यं जानाति। ऋतुसात्म्यम् इत्यनेन कः अभिप्रायः अस्ति? ऋतुसात्म्यम् इत्यनेन ऋतु अनुसारम् इति अभिप्रायः अस्ति। पुरुषः कस्मिन् विषये ऋतुसात्म्यं जानाति? पुरुषः भोजनविषये ऋतुसात्म्यं जानाति। पुनः तस्य इति सर्वनामपदं कस्य कृते प्रयुक्तम्? पुनः तस्य इति सर्वनामपदं पुरुषस्य कृते प्रयुक्तम्। अशितम् अर्थात् तृप्तम् अथवा सन्तुष्टम्। कः सन्तुष्टः भवति? यः उचितभोजनविषये ऋतु अनुसारं जानाति सः पुरुषः सन्तुष्टः भवति। सः पुरुषः कस्मात् सन्तुष्टः भवति? सः पुरुषः आहारात् सन्तुष्टः भवति। सः पुरुषः कस्मात् आहारात् सन्तुष्टः भवति? पुरुषः आद्यात् आहारात् सन्तुष्टः भवति। वर्धते अर्थात् वृद्धिः भवति। यः उचितभोजनोपरि विश्वासं करोति, ऋतु अनुसारम् अपि जानाति, सन्तुष्टः अपि भवति, तस्य किं वर्धते? यः उचितभोजनोपरि विश्वासं करोति, ऋतु अनुसारम् अपि जानाति, तस्य बलवर्णं वर्धते। अत्र बलवर्णम् इत्यनेन कः अभिप्रायः अस्ति? अत्र बलवर्णम् इत्यनेन शक्तिः सौन्दर्यं च इति अभिप्रायः अस्ति। अग्रिमं वाक्यं वर्तते शिष्याः न स्पष्टं भगवन्। शिष्याः उक्तवन्तः हे आचार्य स्पष्टं न अभवत् इति भावः। श्रूयताम् यः पुरुषः आहारविषयकं ऋतुसात्म्यं जानाति तथा आचरति तस्य अशितम् अर्थात् भुक्तं पीतं सर्वम् अपि बलवर्धकं वर्णकान्तिजनकं सुखवर्धकम् आयुवर्धकं च भवति। अतः ऋतोः अनुसारं भोक्तव्यम्। अग्रिमं वाक्यं वर्तते शिष्याः आचार्य धन्यवादाः। अस्य विहगस्य स्वरेण नूनम् अस्माकं ज्ञाने वृद्धिः जाता। पदानां विश्लेषणं शब्दार्थाञ्च पश्यामः। आचार्य इत्यत्र संबोधनवाचकपदम् अस्ति, अर्थात् हे गुरुवर इति। धन्यवादाः अर्थात् वयं धन्यवादं दद्मः इति। अस्य इति विशेषण सर्वनामपदम् अस्ति। विहगस्य इति विहग अकारान्त पुंलिङ्गे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् खगस्य इति। स्वरेण स्वर इति अकारान्त शब्दः तृतीया विभक्तौ एकवचने च अस्ति, अर्थात् ध्वनिना इति। नूनम् इति अव्ययपदम् अस्ति, अर्थात् समीचीनम् इति। अस्माकम् इत्यत्र अस्मद् दकारान्त सर्वनाम पुंलिङ्गे षष्ठी विभक्तौ बहुवचने च अस्ति, अर्थात् छात्राणाम् अथवा शिष्याणाम्। ज्ञाने इत्यत्र ज्ञान इति अकारान्त नपुंसकलिङ्गे सप्तमी विभक्तौ एकवचने च अस्ति, अर्थात् चेतनायाम् इति भावः। वृद्धिः अत्र वृद्धिः इति इकारान्त स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् विकासः इति भावः। जाता
अर्थात् अभवत् इति। भो गुरुवर, अस्य शब्दस्य अर्थः अस्मान् सम्यक्तया बोधितवान्, अत एव धन्यवादाः। अस्य खगस्य ध्वनिना अस्माकं ज्ञाने समीचीना वृद्धिः अभवत् इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। जाता अर्थात् अभवत्। का जाता? वृद्धिः जाता। वृद्धिः इत्यनेन कः भावः अस्ति? वृद्धिः इत्यनेन विकासः इति भावः अस्ति। कीदृशी वृद्धिः जाता? समीचीना वृद्धिः जाता। कुत्र समीचीना वृद्धिः जाता? ज्ञाने समीचीना वृद्धिः जाता। केषां ज्ञाने समीचीना वृद्धिः जाता? शिष्याणां ज्ञाने समीचीना वृद्धिः जाता। शिष्याणां ज्ञाने समीचीना वृद्धिः केन अथवा कथं जाता? शिष्याणां ज्ञाने समीचीना वृद्धिः स्वरेण जाता। शिष्याणां ज्ञाने समीचीना वृद्धिः कस्य स्वरेण जाता? शिष्याणां ज्ञाने समीचीना वृद्धिः अस्य खगस्य अर्थात् विहगस्य स्वरेण जाता। अत्र अस्य इति सर्वनामपदं कस्य कृते प्रयुक्तम्? अत्र अस्य इति सर्वनामपदं विहगस्य कृते प्रयुक्तम्। अग्रिमं वाक्यं वर्तते, आचार्यः प्रियच्छात्राः संक्षेपेण स्वास्थ्यस्य रक्षणाय 4 सूत्राणि सर्वदैव स्मर्तव्यानि। अधुना शब्दार्थान् अवगच्छामः। प्रियच्छात्राः इत्यत्र प्रियच्छात्र अकारान्त पुंलिङ्गे सम्बोधनप्रथमाविभक्तौ बहुवचने च अस्ति, अर्थात् हे शिष्याः इति। संक्षेपेण इत्यत्र संक्षेप अकारान्त पुंलिङ्गे तृतीया विभक्तौ एकवचने च अस्ति, अर्थात् लघुरूपेण इति। स्वास्थ्यस्य अर्थात् शरीरस्य इति। रक्षणाय इत्यत्र रक्षण अकारान्त नपुंसकलिङ्ग शब्दः चतुर्थी विभक्तौ एकवचने च अस्ति, रक्षायै इत्यर्थः। 4 अत्र चतुर् रकारान्त विशेषणवाचक नपुंसकलिङ्गे प्रथमा विभक्तौ बहुवचने च अस्ति, अर्थात् 4 संख्यावाचकानि इति। सूत्राणि अर्थात् संक्षिप्तवाक्यानि इति। सर्वदैव अर्थात् सर्वदा एव, अत्र वृद्धिसन्धिः इति। स्मर्तव्यानि इति स्मृत् धातोः तव्यत् प्रत्ययः स्मर्तव्य इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ बहुवचने च अस्ति, अर्थात् स्मरणं कुर्युः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। स्मर्तव्यानि अर्थात् स्मरणं कुर्यात्, कुर्युः वा। के स्मरणं कुर्युः? छात्राः स्मरणं कुर्युः। छात्राः केषां स्मरणं कुर्युः? छात्राः संक्षिप्तवाक्यानाम् अर्थात् सूत्राणां स्मरणं कुर्युः। छात्राः कतीनां संक्षिप्तवाक्यानां स्मरणं कुर्युः? छात्राः 4 संक्षिप्तवाक्यानां स्मरणं कुर्युः। छात्राः किमर्थं 4 संक्षिप्तवाक्यानां स्मरणं कुर्युः? छात्राः रक्षणाय 4 संक्षिप्तवाक्यानां स्मरणं कुर्युः। छात्राः कस्य रक्षणाय 4 संक्षिप्तवाक्यानां स्मरणं कुर्युः? छात्राः शरीरस्य रक्षणाय 4 संक्षिप्तवाक्यानां स्मरणं कुर्युः। छात्राः शरीरस्य रक्षणाय 4 संक्षिप्तवाक्यानां स्मरणं कदा कुर्युः? छात्राः शरीरस्य रक्षणाय 4 संक्षिप्तवाक्यानां स्मरणं सर्वदा कुर्युः। एव इति अव्ययपदेन कः अभिप्रायः अस्ति? एव इति अव्ययपदेन निश्चयार्थकः इति अभिप्रायः अस्ति। प्रातः काले व्यायामः, नित्यं दन्तविशोधनं, स्वच्छजलेन सुस्नानं, बुभुक्षायां च भोजनम्। अन्वयः अस्ति, प्रातः काले व्यायामः करणीयः, नित्यं दन्तविशोधनं करणीयं, स्वच्छजलेन सुस्नानं करणीयं, बुभुक्षायां च भोजनं करणीयम्। अस्मिन् श्लोके
चत्वारि सूत्राणि सन्ति। प्रातःकाले व्यायामः करणीयः, नित्यं दन्तविशोधनं करणीयं, स्वच्छजलेन सुस्नानं करणीयं, बुभुक्षायां भोजनं करणीयम्। इदानीं प्रथमं सूत्रं पश्यामः। प्रातःकाले व्यायामः करणीयः। अधुना शब्दार्थान् अवगच्छामः। प्रातःकाले इत्यत्र प्रातःकाल अकारान्तशब्दः सप्तमी विभक्तौ एकवचने च अस्ति, अर्थात् उषः काले इति। व्यायामः इत्यत्र व्यायाम अकारान्त पुंलिङ्गे प्रथमा विभक्तौ एकवचनरूपं विद्यते, अर्थात् शरीरचालनक्रिया। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। करणीयम् अर्थात् कुर्यात्। कः करणीयः? व्यायामः करणीयः। कदा व्यायामः करणीयः? प्रातःकाले व्यायामः करणीयः। कैः प्रातःकाले व्यायामः करणीयः? सर्वैः प्रातःकाले व्यायामः करणीयः। सम्प्रति द्वितीयं सूत्रं पश्यामः। नित्यं दन्तविशोधनं करणीयम्। अधुना शब्दार्थान् अवगच्छामः। नित्यम् इति अव्ययपदम् अस्ति, अर्थात् सर्वदा इति। दन्तविशोधनम् इत्यत्र दन्तविशोधन इति अकारान्तशब्दः द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् दन्तधावनम् अथवा दन्तमार्जनम् इति। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। पुनः किं करणीयम्? पुनः दन्तमार्जनं करणीयम्। किं यदा कदा दन्तमार्जनं करणीयम्? न यदा कदा न, नित्यं दन्तमार्जनं करणीयम्। कैः नित्यं दन्तमार्जनं करणीयम्? सर्वैः नित्यं दन्तमार्जनं करणीयम्। दन्तविशोधनम् इत्यत्र कः समासः अस्ति? दन्तविशोधनम् इत्यत्र षष्ठी तत्पुरुषसमासः अस्ति। अधुना तृतीयं सूत्रं पश्यामः। स्वच्छजलेन सुस्नानं करणीयम्। अधुना शब्दार्थान् अवगच्छामः। स्वच्छजलेन, स्वच्छजल अकारान्तशब्दः तृतीया विभक्तौ एकवचने च अस्ति। निर्मलजलेन इति। सुस्नानं, शोभनं स्नानं, सुस्नानं। सुस्नान इति अकारान्तशब्दः प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् सम्यक् स्नानम् अथवा शरीरस्य स्वच्छतायाः कृते स्नानम् इति। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। पुनः किं करणीयम्? पुनः सुस्नानं करणीयम्। सुस्नानम् इत्यनेन कः भावः अस्ति? सुस्नानम् इत्यनेन शरीरस्य स्वच्छतायाः कृते स्नानम् अथवा सम्यक् स्नानम् इति भावः अस्ति। केन सुस्नानं करणीयम्? जलेन सुस्नानं करणीयम्। कीदृशजलेन सुस्नानं करणीयम्? निर्मलजलेन सुस्नानं करणीयम्। सम्प्रति चतुर्थं सूत्रं पश्यामः। बुभुक्षायां भोजनं करणीयम्। अधुना शब्दार्थान् अवगच्छामः। बुभुक्षायां, बुभुक्षा इति आकारान्तस्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् भोक्तुम् इच्छा इति। भोजनम् अर्थात् आहारः इति। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। अन्यत् किं करणीयम्? अन्यत् भोजनं करणीयम्। भोजनं कदा करणीयम्? भोजनं बुभुक्षायां करणीयम्। बुभुक्षायाम् इत्यनेन कः भावः अस्ति? बुभुक्षायाम् इत्यनेन यदा भोक्तुम् इच्छा अस्ति तदा इति भावः अस्ति। कैः बुभुक्षायां भोजनं करणीयम्? सर्वैः बुभुक्षायां भोजनं करणीयम्। भावार्थः अस्ति वयं सर्वे स्वास्थ्यस्य रक्षार्थं चत्वारि सूत्राणि सदैव स्मरणं कुर्याम। नित्यं प्रातःकाले व्यायामः करणीयः, दन्तधावनं करणीयं, स्वच्छजलेन स्नानं करणीयं, बुभुक्षा स्यात् भोजनम् अपि तदैव करणीयम्।
यदि एतादृशं वयं प्रतिदिनं करिष्यामः तर्हि स्वास्थ्यम् अपि सम्यक् भविष्यति। अग्रिमं वाक्यं वर्तते, अत एव अस्माकं ऋषयः अपि प्रार्थनां कुर्वन्ति स्म, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। पदानां विश्लेषणं शब्दार्थान् च पश्यामः। अधुना शब्दार्थान् अवगच्छामः। अत एव अर्थात् चत्वारि सूत्राणि स्मरणाद् एव इति भावः। कुर्वन्ति स्म अत्र क्रि धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तरूपम् अस्ति, अर्थात् अकुर्वन् इति। प्रार्थनाम् इत्यत्र प्रार्थना इति आकारान्तनपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् निवेदनम् इति। ऋषयः ऋषि इति इकारान्तपुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् मुनयः इति। सर्वे अर्थात् प्राणिनः इति भावः। सुखिनः अर्थात् प्रसन्नाः इति भावः। भवन्तु अर्थात् भवेयुः इति भावः। निरामयाः अर्थात् रोगरहिताः इति भावः। भावार्थः अस्ति, चतुर्णां सूत्राणां स्मरणकारणादेव अस्माकं ऋषयः प्राणिसन्दर्भे प्रार्थनां कुर्वन्ति यत् सर्वे जीवाः प्रसन्नाः भवेयुः, अपि च रोगरहिताः भवेयुः इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावं पश्यामः। कुर्वन्ति स्म अर्थात् अकुर्वन्। के अकुर्वन्? ऋषयः अकुर्वन्। ऋषयः काम् अकुर्वन्? ऋषयः प्रार्थनाम् अकुर्वन्। केषां ऋषयः प्रार्थनाम् अकुर्वन्? अस्माकं ऋषयः प्रार्थनाम् अकुर्वन्। प्रार्थनायाः नाम किम् अस्ति? प्रार्थनायाः नाम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इति अस्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इत्यनेन कः अभिप्रायः अस्ति? यत् सर्वे जीवाः प्रसन्नाः भवेयुः, अपि च रोगरहिताः भवेयुः इति भावः। एतावता अस्माभिः ऋतिका इति पाठ्यपुस्तकस्य प्रथमभागस्थद्वितीयः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।